श्रीप्रिया रामानुजदासी अस्मि। मया एतानि 500-100 सुभाषितानि सम्पूर्णतया कण्ठस्थीकृतानि। एतानि सुभाषितानि भवतां कृपया मया क्रमेण व्युत्क्रमेण मण्डूकप्लुत्या व्युत्क्रमेण मण्डूकप्लुत्या श्लोकद्वयेन मण्डूकप्लुत्या श्लोकत्रयेण मण्डूकप्लुत्या संख्याक्रमेण श्लोकान् छन्दांसि तल्लक्षणानि च वक्तुं समर्थास्मि। तद्विहाय मया यदि भवन्तः मह्यं श्लोकस्य कस्यापि पादं वदन्ति चेत् अहं सम्पूर्णं श्लोकमपि वक्तुं प्रयत्नं करिष्यामि। अतः तदनुगुणं मम परीक्षां कुर्वन्तु इत्यहं सविनयं प्रार्थये। दिक्कालाद्यनवच्छिन्नानन्दचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः अस्मत्कृते च परिशुष्यति काचिदन्या धिक्तां च तं च मदनं च इमां च मां च अज्ञसुखमाराध्यः सुखतरमाराध्यते विशेषज्ञः ज्ञानलवदुर्विदग्धं ब्रह्मापि तं नरं नरञ्जयति प्रसह्यमणिमुद्धरेन्मकरवक्त्रदंष्ट्राङ्कुरात् समुद्रमपि सन्तरेत् प्रचलदूर्मिमालाकुलं भुजङ्गमपि कोपितं शिरसि पुष्पवत्थारयेन्नतो प्रतिनिविष्टमूर्खजन चित्तमाराधयेत्। शास्त्रोपस्कृतशब्दसुन्दरगिरः शिष्यप्रदेयागमा विख्याताः कवयो वसन्ति विषये यस्य प्रभोर्निर्थनाः तज्जाड्यं वसुधाधिपस्य कवयस्त्वर्थं विनापीश्वराः कुत्स्यास्युः कुपरीक्षकानमणयो यैरद्घतः पातिताः क्वचित् पृथ्वीशय्यः क्वचिदपि च पर्यङ्कशयनः क्वचिच्छाकाहारः क्वचिदपि च शाल्योदनरुचिः क्वचित् पन्थाधारी क्वचिदपि च दिव्याम्बरधरो मनस्वी कार्यार्थी न गणयति दुःखं न च सुखम् ऐश्वर्यस्य विभूषणं सुजनता शौर्यस्य वाक्संयमो ज्ञानस्योपशमश्रुतस्य विनयो वित्तस्य पात्रे व्ययः अक्रोधस्तपसः क्षमा प्रभवितुर्धर्मस्य निर्व्याजता सर्वेषामपि सर्वकारणमिदं शीलं परं भूषणम्। ततः मण्डूकप्लुतिः संख्याद्वयात् परम्। ओके अलसस्य कुतो विद्या अविद्यस्य कुतो धनम् अधनस्य कुतो मित्रम् अमित्रस्य कुतः सुखम् भग्नाशस्य करण्डपिण्ड आलस्यं हि मनुष्याणां शरीरस्थो महारिपुः नास्त्युद्यमसमो बन्धुः कुर्वाणो नावसीदति भग्नाशस्य करण्डपिण्डिततनोर्म्लानेन्द्रियस्य क्षुधा कृत्वा खुर्विवरं स्वयं निपतितो नक्तं मुखे भोगिनः तृप्तस्तत्पिशितेन सत्वरमसौ तेनैव यातः पथा लोकाः पश्यत दैवमेव हि नृणां वृद्धौ क्षये कारणम्। परिवर्तिनि संसारे मृतः को वा न जायते स जातो येन जातेन याति वंशः समुन्नतिम्। श्लोकद्वयं नास्ति एकं श्लोकम्। परिवर्तिनि संसारे मृतः को वा न जायते स जातो येन जातेन याति वंशः समुन्नतिम्। स्वल्पस्नायुवसावशेषमलिनं निर्मांसमप्यस्थिकं श्वालब्ध्वा परितोषमेति न तु दत्तस्य क्षुधा शान्तये सिंहो जम्बुकमङ्कमागतमपि त्यक्त्वा निहन्ति द्विपं सर्वः कृच्छ्रगतोऽपि वाञ्छति जनः सत्त्वानुरूपं फलम् असन्तो नाभ्यर्थ्या सुहृदपि न याच्यः कृशधनः प्रियान्याय्या वृत्तिर्मलिनमसुभङ्गेऽप्यसुकरम् विपद्युच्चैस्थेयं पदमनुविधेयं च महतां सतां केनोद्दिष्टं विषममसि धारा व्रतमिदम्।
पञ्चत्रिंशत् प्रति मालिनी मालिनी नास्ति मालिनी पञ्चत्रिंशत् प्रति वहति भुवनश्रेणं शेषः फणाफलकस्थितां कमठपतिना मध्ये पृष्ठं सदा च धार्यते तमपि कुरु सदा स च धार्यते तमपि कुरुते क्रोडाधीनं पयोधिरनादरात् अहह महतां निस्सीमानः चरित्रविभूतयः हरिणी रसयुगहयैर् सौम्रौ श्लौगो यदा हरिणी तदा कदर्थितस्य कान्ताकटाक्षविशिखानलुनन्ति यस्य चित्तं न निर्दहति कोपकृशानुतापः कर्षन्ति भूरि विषयाश्च न लोभपाशैः सत् लोकत्रयं जयति कृत्स्नमिदं सधीरः उक्तावसन्ततिलकातभजा जगौगः वह्निस्तस्य जलायते जलनिधिः कुल्यायते तत्क्षणात् मेरुस्वल्पशिलायते मृगपतिः सद्यः कुरङ्गायते व्यालो माल्यगुणायते विशरसः पीयूषवर्षायते यस्याङ्गेऽखिललोकवल्लभतमं शीलं समुन्मीलति अतिकुपितापि सुजना योगेन मृदु भवन्ति न तु नीचाः हेम्नः कठिनस्यापि द्रवणोपायोऽस्ति न तृणाना अञ्जलिस्थानि पुष्पाणि वासयन्ति करद्वयम् अहो सुमनसां प्रीतिः वामदक्षिणयोः समा अर्थेन तु विहीनस्य पुरुषस्य अल्पमेधसः क्रियाः सर्वा विनश्यन्ति ग्रीष्मे कुसरितो यथा अर्थनाशं मनस्तापं गृहे दुश्चरितानि च वञ्चनं चापमानं च मतिमान् न प्रकाशयेत् अहं स्वर्णं न मे दुःखम् अग्निदाहेन ताडने एतत्तु मे महादुःखं गुञ्जया तोलयन्ति माम् अहो किमपि चित्राणि चरित्राणि महात्मनां लक्ष्मीस्तृणाय मन्यन्ते तत्फरेण नमन्त्यपि अहो दुर्जनसंसर्गात् मानः निःपदे पदे पावको लोहसङ्गेन मुद्गरैरभिताड्यते अब्धेः क्षारं जलं पीत्वा गर्जन्ति मधुरं भुविं परोपकारे निरता अब्धेः क्षारं जलं पीत्वा गर्जन्ति मधुरं भुविं वर्षन्ति मधुरं भुविं परोपकारे निरताः कथं मेघानसज्जनाः अपेक्षन्ते न च स्नेहं न पात्रं न दशान्तरं सदा लोकहिते युक्ता रत्नदीपा इवोत्तमाः अधमाधनमिच्छन्ति धनं मानं च मध्यमाः उत्तमा मानमिच्छन्ति मानो हि महतां धनम् अश्वं सिंहक्षुण्णकरीन्द्रकुम्भगलितं रक्ताक्तमुक्ताफलं कान्तारे बदरीधिया द्रुतमगाद्भिल्लस्य पत्नी मुदा पाणिभ्यामतिगुह्यशुक्लकठिनं तद्वीक्ष्य दूरे जहौ अस्थाने पततामतीव महतामेतादृशी स्याद्गतिः शार्दूलविक्रीडितम् सूर्याश्वैर्यदि मत्सजौ सततगाः शार्दूलविक्रीडितम् किन्तेन हेमगिरि किन्ते नम्रतया किमुन्नततया किन्ते घनच्छायया किन्ते पल्लवलीलया किमनया चाशोकपुष्यश्रिया यत्त्वन्मूलनिषण्णखिन्नपथिकस्तोमस्तु वन्नन्वयं न स्वादूनि मृदूनि खादति फलान्युत्कण्ठमुत्कण्ठितं दूरे मार्गान् निवससि पुनः कण्टकैरावृतोऽसि छायाशून्यः फलमपि च ते वानरैरप्यभक्षन् निर्गन्धस्त्वं मधुपरहितः शाल्मले सारशून्यः सेवास्वाकं भवति विफला तिष्ठ निःश्वस्ययामः मन्दाक्रान्त शीते तीते न जाने मेघदूतं न पठितवती मन्दाक्रान्तां बुधिरसनगामोभनौ तौगयुग्मम् एकमेव जानामि
भग्नाशस्य भग्नाशस्य करण्डपिण्डिततनोर्म्लानेन्द्रियस्य क्षुधा कृत्वा खुर्विवरं स्वयं निपतितो नक्तं मुखे भोगिनः तृप्तस्तत्पिषितेन सत्वरमसौ तेनैव यातः पथा लोकाः पश्य तदैवमेव हि नृणां वृद्धौ क्षये कारणम् हंसाः पद्मवनाशया मधुलिखः सौरभ्यलाभाशया पन्थाः स्वादुफलाशया बलिभुजोगृद्धाश्च मासाशया दूरादुन्नतपुष्परागनिकरैर्निस्सारमिथ्योन्नतैर्रेरेशाल्मलिपादपप्रतिदिनं केन त्वमावाञ्छितः वहति भुवनश्रेणी वहति भुवनश्रेणिं शेषः फण पद्यं जातमस्ति भवत्येव हर्तुर्याति हर्तुर्याति न गोचरं किमपि शं पुष्णाति यत्सर्वदाप्यर्थिभ्यः प्रतिपाद्यमानमनिशं प्राप्नोति वृद्धिं परां कल्पान्तेष्वपि न प्रयाति निधनं विद्याख्यमन्तर्धनं येषां तान् प्रतिमानमुच्चत नृपाः कस्तैः सह स्पर्धते अधिगतपरमार्थान् पण्डितान् मावमंस्थाः तृणमिव लघुलक्ष्मीर्नैव तान् संवृणद्धि अभिनवमदलेखाश्यामगण्डस्थलानां न भवति विसतन्तुर्वारणं वा